ॐ विष्णवे नमः करत श्रवणकरतः तु श्रीविष्णुस्तुति ब्रह्मोवाच नमाश्याब्धिवासाय नागपर्यङ्कशायिने नमा श्रीकरसंस्पृष्ट दिव्यपादाय विष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तर्चासनाय देवाय गोविन्दाय नमो नमः नमाक्षिराब्धिकल्लस्पृष्टमात्राय शार्गिने नमो रविन्दपादाय पद्मनाभाय विष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभाङ्गाय सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शार्गिने चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदावृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवनामार्तिनाशाय भीम कृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः